दृश्यते किल? आम्। प्रारम्भं कुर्मः। मङ्गलं करोमि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन्नात्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम राष्ट्रं विश्वगुरुं पुनः। येनाक्षरसमाम्नाय मधिगम्य महेश्वरात्, कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अद्यतन अस्माकं विषयः लृङ् लकारः। पठनक्रमे अद्य अन्तिमः लकारः वर्तते। लृङ् लकारः इति बहु सरलः लकारः तथा रोचकः अस्ति। तत्र यदि अवगमनं भवेत् चेत् वाक्यनिर्माणे आनन्दः अपि आगच्छति। प्रथमम् एकवारं तस्य रूपाणि पश्यामः। क्रि धातुः करोति इति डुक्रिन् कर्णे, तस्य लृङ् लकार परस्मैपदी रूपम् एवं चलन्ति। कः का वा पठितुम् इच्छति? अहं पठामि महोदय। आम्। अकरिष्यत्, अकरिष्यताम्, अकरिष्यन्। मध्यमपुरुषे अकरिष्यः, अकरिष्यतम्, अकरिष्यत। उत्तमपुरुषे अकरिष्यम्, अकरिष्याव, अकरिष्याम। बहु सम्यक्। आम्, सुषमा महोदय एतस्य आत्मनेपदी रूपाणि पठतु। हरि ओम्। अस्ति वा सुषमा महोदय? हरि ओम्। माम् आहूतवान् वा? दक्षिणामूर्तिः। अस्तु, आम्, भवान् पठतु महोदय। अकर्षयत, अकर्षयताम्, अकर्षद्ध, अकर्षताः, अकर्षेताम्, अकर्षद्वम्, अकर्ष्ये, अकर्ष्यावहि, अकर्ष्यामहि। आम्, सम्यक् सम्यक्। एवमेव अन्ये धातवः सन्ति, तेषामपि वयं पठामः। अधुना कः पठति? का वा? ध्वनि। आम् महोदय, पठतु। कर्तरि रुङ् लकार परस्मैपदम्। अपठिष्यत्, अपठिष्यताम्, अपठिष्यन्, अपठिष्यः, अपठिष्यतम्, अपठिष्यत, अपठिष्यम्, अपठिष्याव, अपठिष्याम। आम्, सम्यक् महोदय। अधुना आत्मनेपदी कः का? अन्यः कोऽपि? अवर्धिष्यत, अवर्धिष्यताम्, अवर्धिष्यन्त, सम्यक्। अवर्धिष्यथाः, अवर्धिष्यथाम्, अवर्धिष्यध्वम्, अवर्धिष्ये, अवर्धिष्यावहि, अवर्धिष्यामहि। मीना महोदय एतस्य पठतु। अखादिष्यत्, अखादिष्यताम्, अखादिष्यन्, अखादिष्यम्, अखादिष्यः, अखादिष्यः, अखादिष्यतम्, अखादिष्यत्, अखादिष्यत, अखादिष्यत्। न अखादिष्यत् तु अत्र अस्ति, तकारः पूर्णः।
अखादिष्यत अखादिष्यम अखादिष्यव अखादिष्याम अनन्तरम् अभाषिष्यत् पर्याप्तं महोदय, कृपया अन्यम् अपि क्रमाङ्कः अन्यस्य। महोदय एतस्य मिश्रण लङ् लकार एण्ड् लुट् लकारस्य आम् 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 सत्यं, तदहम् अग्रे वदिष्यामि। एकवारं वयं रूपं जानीमः कथं भवन्ति रूपाणि। आम्, अन्यः कोऽपि पठितुमिच्छति? भाष् धातुः अस्ति। आम्, पठतु। कर्तरि लङ् लकारः आत्मनेपदं लङ् लकारः नास्ति, लृङ् लकारः। क्षम्यतां लङ् लृङ् लकारः। लकारः। अभाषिष्यत अभाषिष्येताम् अभाषिष्यन्त अभाषिष्यथाः अभाषिष्येथाम् अभाषिष्यध्वम् अभाषिष्ये अभाषिष्यावहि अभाषिष्यामहि। आम्, बहु सम्यक्। अधुना वयम् एकवारं जानीमः लृङ् लकार इति किं भवति। लृङ् इति अस्ति अत्र। अगर ये होता तो ये होता ऐसे। भविष्यत्काल नहीं, आम् अगर आम् ये हुआ होता तो ये होता। आम् आम्, ऐसे तद् आगमिष्यते। आम्, सत्यं तदेव। पश्यन्तु, लृट् लकारः अस्ति, तथा लङ् लकारः अस्ति। एतयोः द्वयोः मिश्रणं यदा भवति तदा लृङ् लकारः सम्भवति। एवं यथा अत्र एवम् आगच्छति खलु, लृ इति प्रथम ङ इति एतस्य चेत् एवं सिद्ध्यति। रूपाणि अपि एवमेव भवन्ति एतस्य। कथं रूपाणि भवन्ति इति पश्यामः। यथा अपठिष्यत् अपठिष्यत् एवं यथा लृ इति लृट् लकारस्य अस्ति, ङ इति लङ् लकारस्य अस्ति, तथैव पश्यन्तु तथा अन्ते त अस्ति। अत्र एतौ द्वौ वर्णौ ङ इति इत्युक्ते लङ् लकारस्य, तथा मध्ये आगच्छति ष्य, पठिष्य इति लृट् लकारस्य। इत्युक्ते भविष्यत् कालात्मकः लकारः अस्ति लृट् लकारः, तथा भूतकालं द्योतयति, भूतकालं दर्शयति लङ् लकारः। द्वयोः मिश्रणं यदा भवति तदा एषः लकारः लृङ् लकारः सिद्ध्यति। एतस्य रूपाणि अपि, मध्ये तु लृट् लकारः अस्ति, प्रारम्भे तथा अन्ते लङ् लकारः अस्ति। लृङ् लकारः इति भाववाचकः लकारः भवति। इत्युक्ते एतस्य कालेन सह सम्बन्धः नास्ति। वयं भूतकालार्थमपि वक्तुं शक्नुमः, भविष्यत्कालस्य कृते अपि वक्तुं शक्नुमः। तत्र कालस्य निर्बन्धत्वं नास्ति। अत्र किमपि कोऽपि प्रश्नः अस्ति वा? नो चेत् अभ्यासं कुर्मः वयम्। एक बार हिंदी में बोलिए ना। हाँ, अस्तु अस्तु। लट् लकार जो होता है, क्षम्यतां, लृट् लकार जो होता है ये भविष्यत काल के लिए होता है, तथा लङ् लकार जो होता है ये भूतकाल के लिए होता है। इन दोनों का जब मिश्रण किया जाता है तो लृङ् लकार सिद्ध होता है। रूपों में भी इसी प्रकार की समानता दिखती है। यथा अपठिष्यत्, यह रूप है लृङ् लकार का, पठ धातुः अस्ति। अत्र अ तथा त ये दोनों लङ् लकार के रूप में आते हैं। यथा लङ् लकारस्य पठ धातोः रूपं भवति, उसका रूप होता है अपठत्, ये रूप बनता है। तथा लृट् लकार यानी भविष्य काल का पठ धातु का रूप होता है पठिष्यति।
ऐसा। अधुना ती को हम हटा दें तथा इसका जो लंग लकार है इसके अ को यहां लिखें, अ को यहां लिखें तथा अंत में त लगा दें तो लिंग लकार का रूप सिद्ध हो जाता है। इसी प्रकार से आत्मनेपदी धातु तथा परस्मैपदी धातु दोनों के रूप इसी प्रकार से सिद्ध होते हैं। लृट लकार तथा लंग लकार यानी भविष्य काल तथा भूतकाल, इन दोनों के रूपों का मिश्रण ही लिंग लकार का रूप होता है। अधुना अवगतम? अवगतम। अत्र प्रश्नः अस्ति वा कस्यचित्? अस्तु, पुनः अहम् एकवारं वदामि। लिंग लकार इति भाववाचकः लकारः अस्ति, भाव को प्रदर्शित करता है। इसका काल से किसी भी प्रकार का कोई संबंध नहीं है। भूतकाल के लिए भी बोल सकते हैं, भविष्य काल के लिए भी बोल सकते हैं। तथा लिंग लकार कल्पना मात्र का होता है। कल्पना मुख्य रूपेण कल्पना इति भवति। अत्र कथं कल्पना इति चिन्तयामः। यदि भूतकालस्य कृते वयं वदामः, भूतकाल के लिए बोले कि यदि उसने ऐसा किया होता तो ऐसा हो जाता, इस भाव को बोलने के लिए लिंग लकार का उपयोग होता है। सः यदि एवं करोति पूर्वं तदा तथा एवं भवति, अथवा भविष्य कालस्य कृते अपि वक्तुं शक्नुमः। यदि सः एवं करिष्यति चेत् एवं भविष्यति। इस प्रकार का जो कल्पनात्मक तत्र क्रियातिपत्तिः एवं तस्य शब्दः, तस्य कृते क्रियातिपत्तिः। अधुना तद् उदाहरणैः वयं अवगच्छामः। पश्यन्तु, यदि सः लज्जाम् अत्यक्षत् चेत अधुना तस्य बुभुक्षा न भवेत्। ऐसा इसमें अनिवार्य नहीं है कि आपको दोनों स्थानों पर लिंग लकार का ही उपयोग करना है। यहाँ पर तो भूतकाल लिखा गया है। यदि उसने अपनी लज्जा छोड़ दी होती, संकोच छोड़ दिया होता, तो वो अभी भूखा नहीं होता। इत्युक्ते अत्र तु भूतकालः दृश्यते, अत्र वर्तमानकालः दृश्यते। इत्युक्ते भावः मुख्यः, अत्र कालस्य सम्बन्धः नास्ति। यदि सः लज्जाम् अत्यक्षत्, यदि सः लज्जायाः संकोचस्य त्यागम् अकरोत्, एवं यदि भूतकाले वदामः अकरिष्यत् अथवा चेत् तस्य बुभुक्षा, इत्युक्ते इदानीं सः बुभुक्षितः न भवेत्, एवं वाक्यार्थः। अग्रे पश्यामः। रामः यदि वनं न अगमिष्यत् तर्हि दशरथः न अमरिष्यत्। यदि राम वन को नहीं जाते तो दशरथ अपने प्राण त्याग नहीं करते, परंतु रामः गतवान् तथा तस्य वियोगेन दशरथः स्वप्राण त्यागं कृतवान्। इत्युक्ते अभवत्, परंतु वयम् अग्रे चिन्तयामः यत् एवं भवति चेत् एवं भवति, एवं यदि अभविष्यत् चेत् एवम् अभविष्यत् इति तथा चिन्तनं यदा भवति तदा एतस्य लकारस्य उपयोगः क्रियते। यदि सः अपठिष्यत् चेत् उत्तीर्णः अभविष्यत्। यदि वह पढ़ा होता तो उत्तीर्ण हो जाता। सा यदि सत्यम अवदिष्यत् चेत् आदरम अप्राप्स्यत्। यदि वह सत्य बोलती तो आदर को प्राप्त करती। एवं यदि भूतकालस्य कृते वदामः चेत् या क्रिया पूर्वम् अभवत्, परन्तु अधुना वयं चिन्तयामः यदि एवं भवति चेत् सम्यक्। अधुना चिन्तनमात्रः। अत्र एषः एतद् वाक्यमस्ति। एतस्य उपयोगं वयं भूतकालस्य कृते अपि कर्तुं शक्नुमः, भविष्यकालस्य अपि कृते कर्तुं शक्नुमः। यदि सः अपठिष्यत् चेत् उत्तीर्णः अभविष्यत्। यदि वह पढ़ेगा तो उत्तीर्ण हो जाएगा। यदि उसने पढ़ा होता तो वह उत्तीर्ण हो जाता।
द्वयोः अर्थः एतस्मिन् वाक्ये अस्ति। इत्युक्ते कालेन सम्बन्धः नास्ति, तत्र भावस्य सम्बन्धः। यः वक्तुः अस्ति एतस्य वाक्यस्य, तस्य इच्छा का अस्ति? सः भूतकालस्य कृते वक्तुम् इच्छति अथवा भविष्यकालस्य कृते, तदत्र अस्ति। अवगतः किल कथं वाक्यनिर्माणं भवति, प्रयोगः कथं भवति वाक्यस्य? वाक्य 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 शुरू में वो यदि आ ही जाता ना, यदि से शुरू होता है तो प्रायः आगच्छति। प्रायः परन्तु आम् आम्, परन्तु यदि वयं सम्यक् रूपेण एतस्य विषये वदामः चेत् आवश्यकता अपि एवं नास्ति यद् वक्तव्यमेव। अहम् अपठिष्यं चेत् उत्तीर्णः अभविष्यम्, एवमपि यदि इति नास्ति, परन्तु अवगमनाय सम्यक रूप से उसका अवगमन हो हमें, इसीलिए यदि और तर्हि अथवा चेत नो चेत यदि चेत एवं यदा तदा एतेषाम् उपयोगः क्रियते। शीघ्रं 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 म्हणजे यानी पहचान में आ जाता यदि लिखा चेत नो चेत। आम आम सत्यम। यदि बालकः सावधानेन अगमिष्यत् तर्हि न अपतिष्यत्। यदि बालक सावधान पूर्वक इत्युक्ते सम्यक रूपेण गच्छति स्म चेत् सः न पतति। अत्र भूतकालः उक्तः मया एतस्मिन् वाक्ये, परन्तु एतदेव वाक्यं वयं भविष्यकालस्य कृते अपि प्रयोगं तस्य कर्तुं शक्नुमः। यदि बालकः सावधानेन अगमिष्यत् तर्हि न अपतिष्यत्। यदि बालक सावधानी से जाएगा तो नहीं गिरेगा, अथवा यदि बालक सावधानी से गया होता तो नहीं गिरता। भूतकालस्य अर्थः तथा भविष्यकालस्य अर्थः अत्र उभौ स्तः। यदि त्वम् अल्पं भोजनम् अखादिष्यः चेत् स्थूला न अभविष्यत्। यदि तुमने कम भोजन खाया होता तो स्थूला इत्युक्ते मोटी, अत्र स्त्रीलिङ्गस्य कृते अस्ति, न होती एवं। यदि वयं सम्यक्, अत्र विसर्गः हलन्तः भवेत्, यदि वयं सम्यक् अभाषिष्यामहि चेत् उत्तमाः वक्तारः भविता स्मः। पश्यन्तु एतस्मिन् वाक्ये अत्र तु अस्ति लृङ् लकारः, अत्र अस्ति लुट् लकारः। इत्युक्ते एकवारम् एव एतस्य उपयोगमपि कर्तुं शक्नुमः। एवं नास्ति यत् वाक्ये द्विवारं लृङ् लकारस्य एव उपयोगः कर्तव्यः। आवश्यक नहीं है कि दोनों बार लृङ् लकार का ही उपयोग किया जाए, अन्य लकार का भी उपयोग कर सकते हैं। यथा अत्र मया विधिलिङ् लकारस्य उपयोगः कृतः, अत्र लुट् लकारस्य उपयोगः कृतः। एवं वयं वाक्यानि एतस्य निर्मातुं शक्नुमः। तथा सरलः भवति, सरलः लकारः उत्तमः, तथा सामान्य संभाषणे अपि एतस्य वयम् उपयोगं कर्तुं शक्नुमः। एतस्य रूपाणि अपि सरलानि। लङ् तथा लृट् लकारस्य रूपाणि यः जानाति सः। आम् आम् वदतु। ध्वनिः न आगच्छति। महोदय ध्वनिः न आगच्छति, पुनः वदतु। कत्वतु प्रयोग आम्, भवत्याः ध्वनिः सम्यक् न आगच्छति महोदय। सिद्धं भवति। ध्वनिः न श्रुतं। प्रश्नः किं न श्रुतः? तवतु तवतु। ओ आम्, एतत् तवतु प्रयोगं सिद्धं भवति एतस्मिन् वाक्ये। आम्, पश्यतु। आम्, लङ् लकारस्य स्थाने सिद्धं तवतु तवतु प्रत्यय सिद्धं भवति वाक्ये। न न न, एतस्मिन् वाक्ये न भवति। यदि कर्तुम् इच्छामः चेत् कर्तुं शक्नुमः। यथा यदि सः इदानीं महोदय
आम् आम् अधुना पूर्णम् एकवारं प्रश्नं पृच्छतु किम् इच्छति भवती? यदि बालकः यदि बालकः सावधानेन पठितवान् तवतु यस् अहं मन्ये बहु विलम्बेन ध्वनिः प्राप्नोति भवती, ध्वनिं प्राप्नोति। इच्छति अपठिष्यत् स्थाने यदि पठितवान् वा पठितवती उपयोगं करोतु तत् चलति वा? यदि वदति चेत् चलति, तत्र समस्या नास्ति। तव तु प्रत्ययं वदति चेत्, परन्तु अहं वदामि तव तु प्रत्यय सिद्धं भवति वाक्ये लङ्लकारस्य विहाय। आम् भवति, आम् लङ्लकारस्य स्थाने तु भवति, परन्तु लृङ्लकारस्य स्थाने न वक्तुं शक्नुमः। भावः सम्यक रूपेण न आगच्छति। उसका भाव जो लिंग लकार का जो भाव है वो इसी लिंग लकार में ही बैठेगा। तव तो प्रत्यय तो है कि जो हो चुका है उसको अपन वर्णन, उसका वर्णन जब किया जाता है तो तव तो प्रत्यय उपयोग किया जाता है, परंतु लिंग लकार जो हो चुका अथवा होने वाला है दोनों के अर्थ में होता है। और वयम तत्र अस्माकं कल्पना एव भवति तत्र इति। अवगतः? महोदय अस्तु, तस्याः पार्श्वे ध्वनिः बहु विलम्बेन गच्छति। आम्, अन्यः कस्यचित् कोऽपि प्रश्नः अस्ति वा? हरि ओम्। मम ध्वनिः तु आगच्छति? आमाम्। अस्तु, वाक्यनिर्माणं कुर्मः। एतेषु धातुषु अथवा यस्य भवन्तः इच्छन्ते कर्तुं शक्नुमः। अहं करोमि वा? आमां, निश्चयेन। यदि सा सम्यक् शास्त्रीयसङ्गीतस्य ज्ञानम् अपठिष्यत् चेत् उत्तमा गायिका अभविष्यत्। बहु सम्यक्, उत्तमं वाक्यम्। दूसरी तरीके से चेत उत्तमा गायिका भवेत् अपि वक्तुं शक्नोमि वा? आम् आम् आम्, सत्यम्। धन्यवादः। पश्यन्तु, ये लकाराः भाववाचकाः भवन्ति। जो भाववाचक लकार होते हैं उनका काल से संबंध नहीं है। उनका काल से संबंध नहीं है। हमारा भाव क्या है वह मुख्य होता है उधर। आम महोदय वदतु। मीना महोदय, भवती एकवारं बहिः गच्छतु, पुनः आगच्छतु। भवत्याः पार्श्वे ध्वनिः बहु विलम्बेन आगच्छति। यदि कृष्ण अर्जुनस्य साथी अभविष्यत् तर्हि पाण्डवाः विजयम् अभवत्। आम् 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 सरि। इदानीं श्रूयते महोदय? मीना महोदय, श्रूयते ध्वनिः? आम् आम्, एकवारं बहिः गच्छतु, पुनः आगच्छतु। भवत्याः नेटवर्क समस्या अस्ति तत्र। आम्, अन्यः कोऽपि वाक्यं वक्तुम् इच्छति? यदि वृष्टिः न अभविष्यत् तर्हि आम्रफलानि न अपतिष्यन्। सम्यक् सम्यक्। खादनविषये रुचिः। अन्यः कोऽपि? इदानीं श्रूयते? आम् महोदय। न श्रूयते। यदि कृष्णः अर्जुनस्य साक्षी अभविष्यत् तर्हि पाण्डवानां विजयम् अभविष्यत्। आम् आम्, परन्तु सः तु सारथिः अभवत् एव तत्र। आम्, वाक्यं व्याकरणदृष्ट्या तु सम्यक् अस्तु, सम्यक् अस्ति।
आम्, अन्यः कोऽपि वक्तुम् इच्छति? महोदय आम्, किम् अहं श्रूयते प्रयत्नं महोदय। करोमि। वदतु महोदय, कः वदति? आम् आम्, नमो नमः, मम नाम वदतु। दीनानाथः अस्ति। अहम् एकं प्रयत्नं करोमि। आम्, यदि अहम् अभ्यासम् अकरिष्यम् जय तर्हि उत्तीर्णः अभविष्यम्। बहु सम्यक्, उत्तमम् उत्तमं महोदय। धन्यवादः। आम्, अस्तु, एतस्मिन् विषये कस्यापि प्रश्नः अस्ति चेत् पृच्छन्तु। आम्, अस्ति एव। आम्, एकं तु तत्र सन्देहः ईदृशः अस्ति। मम शब्दः श्रूयते वा महोदय? आम् आम्, श्रूयते। हा, नमो नमः। अहम् एवं प्रकारेण पृच्छामि यत् तत्र यदि क्रियायां तत्र क्रियानिष्पत्तिः न जाता तर्हि भविष्यत्काले तस्य प्रयोगः शक्यते, किन्तु भूतकाले अपि तादृशः प्रयोगः कथं भविष्यति इति मम सन्देहः अस्ति। मध्ये भवतः ध्वनिः अवरुद्धः जातः, पुनः पृच्छतु महोदय। क्षम्यताम्। अत्र लृङ्लकारे तत्र भविष्यत्काले तु क्रिया तु न पूर्णा जाता, तेन भविष्यत्काले तु एतादृशी कल्पना सम्यक् कर्तुं शक्यते, किन्तु भूतकाले कथं क्रियायाः निष्पत्तिः एव न जाता, तर्हि भूतकाले तादृशी क्रिया कथं कर्तुं भावयितुं शक्यते इति मम सन्देहः अस्ति। आमाम्, भूतकाले क्रिया तु जाता, परन्तु वयम् अधुना चिन्तयामः यदि सा क्रिया एवं यदि भवति स्म चेत् इतोपि सम्यक्। यदा एषः भावः आगच्छति तदा यदा अहं यदि सम्यक् रूपेण अधाविष्यं चेत् स्पर्धायां प्रथमं स्थानम अप्राप्स्यम्। मैं यदि ठीक प्रकार से दौड़ा होता तो स्पर्धा में प्रथम स्थान पा गया होता। इत्युक्ते दौड़ने की जो क्रिया है, धावनस्य क्रिया तो पूर्णा जाता, परन्तु अधुना अहं चिन्तयामि यदि एवम् अकरिष्यं चेत् एवं सम्यक् अभविष्यत्, एवं तथा यदा भावः तदा लृङ्लकारः। अस्तु महोदय, आम् आम्, धन्यवादः। पीयूष महोदय, आम्, समय परिवर्तन अद्य कृते एव अस्ति वा अद्यतन? सर्वदा अद्य एव। श्वः तु तदेव 9:00 धन्यवादः। अस्तु, वयं समापयामः। 10 लकाराः अस्माकं पूर्णाः जाताः। श्वः एतेषां लकाराणां किञ्चित् पुनर्स्मारणं कृत्वा पुनस्मारणं करिष्यामः। तत्र येषां लकाराणाम् आवश्यकता अस्माकं सामान्यसम्भाषणे भवति तेषां लकाराणां विषये पुनः स्मारणम् अधिकं कृत्वा वयं लकारपरिचयम् इति समापयिष्यामः। कृपया ये लकाराः यथा लृङ् लकारः, लृट् लकारः, लट् लकारः, लोट् लकारः, विधिलिङ् लकारः तथा लङ् लकारः, एते 6 लकाराः सन्ति। एतेषु कापि शङ्का अस्ति चेत् श्वः पृच्छन्तु। वाक्यनिर्माणं कथं क्रियते एकवारं प्रयासं कृत्वा आगच्छन्तु, तदा इतोपि अस्माकम् अभ्यासः सम्यक् भविष्यति। अस्तु, समापयामः। शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। नमस्काराः सर्वेभ्यः। श्वः मिलिताः स्मः। धन्यवादः। पुनर्मिलामः। धन्यवादाः।